त्रयोदशं दशकं 13 हिरण्याक्षवधम्। हिरण्याक्षं तावत् वरदभवदन्वेषणपरं चरन्तं साम्वर्ते पयसि निजजङ्घापरिमिते। भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दंस्तव बलम्। स मायावी विष्णुः हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः। नदन् क्वासौ इति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदगात्। अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन्। महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावादाय प्रसभमुदयुङ्क्तामृधविधौ। गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता। रणालोकौत्सुक्यात् मिलति सुरसङ्घे धृतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे। गदोन्मर्दे तस्मिन् तव खलु गदायां दितिभुवः गदाघातात् भूमौ झटिति पतितायामहः भोः। मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे। ततः शूलं काल प्रतिमऋषि दैत्ये विसृजति त्वयि चिन्दत्येतत् करकलितचक्रप्रहरणात्। समारुष्टो मुष्ट्या स खलु वितुदंस्त्वां समतनोत् गलन्माये मायाः त्वयि किल जगन्मोहनकरीः। भवचक्रज्योतिष्कणलव निपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसम्। गरिष्ठाभिर्मुष्टि प्रहृतिभिरभिघ्नन्तमसुरं स्वपादाङ्कुष्टेन श्रवणपदमूले निरवधिः। महाकायः सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रात् अपतदृशिभिः श्लाघितहतिः। तदा त्वामुद्दाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुम्। त्वचि छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोङ्घ्रौ सृगपि वदने चोदरयिडा। ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः। मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन्। स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।
श्रीगुरुवायूरप्पा शरणं श्रीहरये नमः।